ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 9। स्थितः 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 स कमलोद्भवः स कमलोद्भवः स कमलोद्भवः स्थितः स कमलोद्भवः स्थितः स कमलोद्भवः स्थितः स कमलोद्भवः। तव हि तव हि तव हि नाभिपङ्केरुहे नाभिपङ्केरुहे नाभिपङ्केरुहे। स्थितः स कमलोद्भवस्तव हि स्थितः स कमलोद्भवस्तव हि स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे नाभिपङ्केरुहे नाभिपङ्केरुहे। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे। कुतः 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 स्वित् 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 कुतस्वित् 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 इदम् इदम् इदं कुतस्त्विदिदं कुतस्त्विदिदं कुतस्त्विदिदम्। अम्बुधौ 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 उदितम् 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 अम्बुधौ उदितम् अम्बुधौ उदितम् अम्बुधौ उदितम् अम्बुधौ उदितम् अम्बुधौ उदितम् अम्बुधौ उदितम्। कुतस्त्विदिदं कुतस्त्विदिदं कुतस्त्विदिदम् अम्बुधौ उदितम् अम्बुधौ उदितम् अम्बुधौ उदितम्। कुतस्त्विदिदमम्बुधौ उदितम् कुतस्त्विदिदमम्बुधौ उदितम् कुतस्त्विदिदमम्बुधौ उदितम्। इति अनालोकयन् इति अनालोकयन् इति अनालोकयन् इत्यनालोकयन् इत्यनालोकयन् इत्यनालोकयन्। कुतस्त्विदिदमम्बुधौ उदितं कुतस्त्विदिदमम्बुधौ उदितं कुतस्त्विदिदमम्बुधौ उदितम् इत्यनालोकयन् इत्यनालोकयन् इत्यनालोकयन्। कुतस्त्विदिदमम्बुधौ उदितमित्यनालोकयन् कुतस्त्विदिदमम्बुधौ उदितमित्यनालोकयन् कुतस्त्विदिदमम्बुधौ उदितमित्यनालोकयन्। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्विदिदमम्बुधौ उदितमित्यनालोकयन्। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्विदिदमम्बुधौ विदितमित्यनालोकयन्। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्त्विदिदमम्बुधौ मुदितमित्यनालोकयन्। तत् ईक्षण कुतूहलात् तत् ईक्षण कुतूहलात् तत् ईक्षण कुतूहलात् तदीक्षण कुतूहलात् तदीक्षण कुतूहलात् तदीक्षण कुतूहलात्। प्रतिदिशं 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 विवृक्त आननः विवृक्त आननः विवृक्त आननः विवृक्ताननः विवृक्ताननः विवृक्ताननः। तदीक्षणकुतूहलात् प्रतिदिशं विवृक्ताननः तदीक्षणाकुतूहलात् प्रतिदिशं विवृक्ताननः तदीक्षणकुतूहलात् प्रतिदिशं विवृक्ताननः। चतुः वदनतां चतुः वदनतां चतुः वदनतां चतुर्वदनतां चतुर्वदनतां चतुर्वदनताम् आगत् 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 चतुर्वदनतामागत् चतुर्वदनतामागत् चतुर्वदनतामागत्। विकसत् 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 चतुर्वदनतामागत् विकसत् चतुर्वदनतामागत् विकसत् चतुर्वदनतामागत् विकसत्। अष्टदृष्टि अम्बुजाम्। अष्टदृष्टि अम्बुजाम् अष्टदृष्टि अम्बुजाम् अष्टदृष्ट्यम्बुजाम् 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 चतुर्वदनतामागद्विकसत् अष्टदृष्ट्यम्बुजाम् चतुर्वदनतामागद्विकसत् अष्टदृष्ट्यम्बुजाम् चतुर्वदनतामागद्विकसत् अष्टदृष्ट्यम्बुजाम् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामागद्विकसत् अष्टदृष्ट्यम्बुजाम् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामागद्विकसदष्टदृष्ट्यम्बुजाम् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामागद्विकसत् अष्टदृष्ट्यम्बुजाम्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। स्थितः स कमलोद्भवः तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन्। तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्।